श्रीवेदपुरुषाय नमः। हरिः ॐ। अपो देवा मधुमतीरगृह्णन्नोर्जसवती राजसवश्चितानाः जाभिर्मित्रा वरुणावभ्यखिञ्चन्या भिरिन्द्रमनयन्नत्यरातीः वृषण ऊर्मिरसि राष्ट्रदा राष्ट्रं मे देहि स्वाहा। वृषण ऊर्मिरसि राष्ट्रदा राष्ट्रममुखमयि देहि वृखसेन श्रीराष्ट्रदा राष्ट्रं मे देहि स्वाहा। वृखसेन श्रीराष्ट्रदा राष्ट्रममुखमयि देह्यर्थे तस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहार्थे तस्थ राष्ट्रदा राष्ट्रममुखमयि दत्तौ जसवती स्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहौ जसवती स्थ राष्ट्रदा राष्ट्रममुखमयि दत्तापः परिवाहिणी स्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहापः परिवाहिणी स्थ राष्ट्रदा राष्ट्रममुखमयि दत्तापां पतिरसि राष्ट्रदा राष्ट्रं मे देहि स्वाहा। पां पतिरसि राष्ट्रदा राष्ट्रममुखमयि देह्यपाङ्गर्भो श्रीराष्ट्रदा राष्ट्रं मे देहि स्वाहा। पाङ्गर्भो श्रीराष्ट्रदा राष्ट्रममुखमयि देहि सोर्जत्वचसस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। सोर्जत्वचसस्थ राष्ट्रदा राष्ट्रममुखमयि दत्त सोर्जवर्चसस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। सोर्जवर्चसस्थ राष्ट्रदा राष्ट्रममुखमयि दत्तमान्दास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। मान्दास्थ राष्ट्रदा राष्ट्रममुखमयि दत्तव्रजक्षितस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। व्रजक्षितस्थ राष्ट्रदा राष्ट्रममुखमयि दत्तवाशास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। वाशास्थ राष्ट्रदा राष्ट्रममुखमयि दत्तशविष्ठास्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। शविष्ठास्थ राष्ट्रदा राष्ट्रममुखमयि दत्तशकवारीस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। शकवारीस्थ राष्ट्रदा राष्ट्रममुखमयि दत्तजनभृतस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। जनभृतस्थ राष्ट्रदा राष्ट्रममुखमयि दत्तविषवभृतस्थ राष्ट्रदा राष्ट्रं मे दत्त स्वाहा। विषवभृतस्थ राष्ट्रदा राष्ट्रममुखमयि दत्तापः स्वराजस्थ राष्ट्रदा राष्ट्रममुखमयि दत्त मधुमतेर्मधुमतेभिः प्रत्यन्तां महिक्षतरं क्षत्रिया यवन्वाना अनाधृष्टाः सीदत सहौजस महिक्षतरं क्षत्रिया यदधतीः सोमस्यत्विखिरसितवेवमेतविखिर्भूयात् अग्नये स्वाहा सोमाय स्वाहा सवित्रे स्वाहा सरस्वत्यै स्वाहा पूषणे स्वाहा बृहस्पतये स्वाहेन्द्र यस्वाहा घोखाय स्वाहा श्लोकाय स्वाहा गुंशाय स्वाहा भगाय स्वाहार्जम्मणे स्वाहा पवित्रे स्थ वैष्णव्यौ सवितर्वः प्रसव उत्पुनाम्यच्छिद्रेण पवित्रे न सूर्जस्य रश्मिभिः। अनिभ्रष्टमसि वाचो बन्धुस्तपूजाः सोमस्य दात्तरमसि स्वाहा राजस्वाहा। सधमादोद्यं मणिनीराप एता अनाधृष्टा अपस्य वसानाः पस्त्यासु चक्रे वरुणः सधस्थमपागुंषि शर्म त्रेतमासवन्तः। क्षतरस्य वामासि क्षतरस्य जराजवासि क्षतरस्य जो निरासि क्षतरस्य न भीरसेन्द्रस्य वार्त्रघनामासि मित्रस्य शिवरुणस्यासितवायायं व्रतरं वधेत। द्रेवासि क्षुमासि पातैनं पराञ्चं पातैनं प्रत्यञ्चं पातैनं तर्जञ्चं दिग्भ्यः पात। आविर्मर्जा आवित्त अग्निर्गृहपतिरावित्त इन्द्र वृद्धशरवा आवित्तौ मित्रावरुणौ धृतव्रता वा वित्तः पूषा विश्ववेदा आवित्तेद्या वा पृथिवी विश्वशम्भुवा वा वित्त दितिरुरुशर्म। अवेष्टादन्दशूकाः पराची मारोह गायत्री वतुरथन्तरग्ं सा मत्रिवृत्स्तोमो वसन्त अरेतुर्ब्रह्मद्रवीणन् दक्षिणामारोहत्रष्टुप्त्वा वतु बृहत्साम पञ्चदशस्तोमो ग्रीक्ष्म अरेतुः क्षतरन्दरवीणं परतीचि मारोह जगति त्वा वतु वैरूपगुं साम सप्तदशस्तोमो परेखा रेतुर्विद्रवीणमोदीची मारोहा नष्टुप्त्वा वतु वैराजगुं सामैकविगुंशस्तोमः शरदऋतुः फलन्द्रवीणमूर्ध्वा मारोह पङ्क्तिस्त्वा वतु शाक्वररैवते सामनेत्तरिणवतरायस्त्रिगुं शौस्तोमौ हेमन्तशिशिर वरेतो वर्चोद्रवीणं प्रत्यस्तन्नमुचेः शिरः। सोमस्य तवेव मे त्वेभिर्भूयात मृत्योः पास्य जोषि सहोऽस्यमृतमसि हिरण्यरूपा उखस विरोक उभाविन्द्रा उदितः सूर्यश्च आरोहतं वरुणमितरगर्तन्ततश्चक्षाथ मदितिं दितिं च मित्रोऽसि वरुणोऽसि सोमस्य तवाद्यं मनेन भिखिञ्चाम्यग्नेर्भ्राजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेण क्षतराणां क्षतरपतिरेध्यति दिद्योन्पाहि। इमं देवा असपत्नगुं सुबध्वं महते क्षतराय महते ज्यैष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय। इममुख्यापुतरममुख्यै पुतरामस्यै विष एखवो मी राजा सोमोऽस्माकं ब्रह्मणानागुं राजा। परापर्वतस्य वृषभस्य पृष्ठान्न वश्चरन्ति सवासि च इयानाः। ता आववृत्तरन्नधर गुदक्ता अहिं बुध्न्यमनुरीयमाणाः। विष्णोर्विक्रमणमासि विष्णोर्विक्रान्तमासि विष्णोः क्रान्तमासि। प्रजापतेन त्वदेतान्यन्यविश्वारूपा निपरिता बभूव। जत्कामास्ते जुहुमस्तन्न अस्त्वायाम मुख्य पिता सा वस्य पिता वयग्गुस्यामपतयो रयीणाग्गुस्वाहा। रुद्रजत्ते करीमि परन्नाम तस्मिन् होतामसि मे ष्टमसि स्वाहा। इन्द्रस्य वज्रसि मित्रा वरुणयोस्त्वा परशास्त्रोः परशिखा जुनज्मि। अव्यथायैत्वा स्वधायैत्वा हृष्टो अर्जुनो मारुतां परसवे न जयापा मनसा समिन्द्रियेण। मात इन्द्र ते भयन्तु राखाडयुक्तासो अब्रह्मता विदसाम। तिष्ठारथमधियं वज्रहस्ता रश्मीन् देवजमसि स्वश्वान्न। अग्नये गृहपतये स्वाहा। सोमाय वनस्पतये स्वाहा। मरुतामोजसे स्वाहेन्द्रस्येन्द्रिय यस्वाहा। पृथिवीमातर्मामाहिगुंसेर्म अहन्त्वाम हग्गुं सह शुचिखद्वसुरन्तरिक्षसद्धोता वेदिखदतिथर्दुरोणसत नृखद्वरसदृतसद्व्य मसदब्जा गोजा ऋतजा अद्रिजा अरितं बृहत। इयदस्यायुरस्या यर्मयिधेः जुङ्गसिभर्च मयिधेस्योर्गस्योर्जं मयिधेः। इन्द्रस्य वां वीर्जकृतो बाहु अभ्युपावहरामि। स्योनासि सुखदासि क्षतरस्य जो निरसि। स्योनामासीद सुखदा मासीद क्षतरस्य जो निमासीद। निखसादधृतव्रतो वरुणः पस्त्यास्वा साम्राज्याय सुक्रतुः। अभिभूरस्येतास्ते पञ्चदिशः कल्पन्तां ब्रह्मंस्त्वं ब्रह्मासि सविता सीसत्यपरसवो वरुणो सीसत्यौजा। इन्द्रोऽसि विषौजा रुद्रोऽसि सुषेवः। बहुकारश्रेयस्कर भूयस्करेन्द्रस्य वज्रोऽसि तेन मे रध्या। अग्निः परेथर्धर्मणसपतिर्जोखाणो अग्निः परेथर्धर्मणसपतिराज्यस्य वे तु स्वाहा स्वाहा। क्रेताः सोर्जस्य रश्मिभिर्जातध्वग्गुं सजातानां मध्यमेष्ठ्याय। सवितरा परसवितरा सरस्वत्या वाचा त्वष्ट्रारूपैः पूषणा पशुभिरिन्द्रेण समे बृहस्पतिना ब्रह्मणा वरुणेनौजसाग्निना तेजसा सोमेन राज्ञा विष्णुना दशम्या देवतया परसूताः परसर्पामि। अश्विभ्यां पच्यस्वा सारस्वत्यै पच्यस्वेन्द्राय सुत्राम्णे पच्यस्वा। वायोः पूतः पवित्रेण प्रत्यङ्गक्षोमो अतिश्रुतः इन्द्रस्य जुज्झः सखा। कुविदङ्गजवमन्तो जवञ्चिद्यथा दान्त्यनुपूर्वं वियूय। इहे हैखाङ्कृणु हि भोजना निजे बर्हिखो नम उक्तेञ्जन्ते। उपयामगृहीतोऽस्यश्विभ्यान्तवा सरस्वत्यै त्वेन्द्राय तवा सुत्राम्णे जुभग्गुं सुरा मम शविना नमुचा वा सुरे सचा विपिपाना शुभसपति इन्द्रं कर्म स्वावतम् उत्तरमिव पितरा वशविनो भेन्द्रावथुः काव्यैर्दग्गुं सनाभिः जत्सुरामं व्यपिबः शचीभिः सरस्वती तव मघवन्नभिषणक। हरिः ओम्।